नमस्सर्वेभ्यः सुस्सायञ्च। अद्य नवविधकालमानानां विषये पठामः। ब्राह्मं, दिव्यं, पित्र्यं, प्राजापत्यं, गौरवं, सौरं, सावनं, चान्द्रम्, आर्क्षम् अर्थात् नक्षत्रं चेति नवमानानि सन्ति। एकां कारिकायाम् एवम् उच्यते। अयं सूर्यसिद्धान्तस्य मानाध्याये प्रथमः श्लोकः भवति। ब्राह्मं दिव्यं तथा पित्र्यं प्राजापत्यं च गौरवं सौरं च सावनं चान्द्रम् आर्क्षं मानानि वै नव। एतेषु सौरं, सावनं, चान्द्रं, नक्षत्रं च मनुष्यमानानि सन्ति। आदौ सौरस्य विषये पश्यामः। सङ्क्रान्त्या सौर उच्यते। ग्रहकेन्द्रबिन्दोः राशिप्रवेशकालस्य नाम सङ्क्रान्तिः। सङ्क्रान्तिः सर्वेषां ग्रहाणां भवति, परं स्नानदानादिषु सूर्यस्यैव सङ्क्रान्तिः प्रयुज्यते। अतः सङ्क्रान्तिशब्दात् सूर्यसङ्क्रान्तेरेव ग्रहणं भवति। सूर्यकेन्द्रबिन्दोः प्रथमराशिप्रवेशकालात् अन्यराशिप्रवेशकालं यावत् एकः सौरमासः, अर्थात् मेषराशिः, वृषभराशिः एवमस्ति खलु। तत्र मेषराशौ मीनराशेः अनन्तरं तद् सूर्यः एवं नास्ति, सूर्यः स्थितं भवति किन्तु एवं गच्छति इति भाति खलु। एवं मीनराशेः अनन्तरम् अन्तिम तद् स्थान अनन्तरं यदा मेषराशौ प्रविशति, मेषराशौ प्रवेशनसमयादारभ्य मेषराशस्य गमनपर्यन्तं, तदेव अत्र मेषराशेः अनन्तरं यदा वृषभराशिं प्रविशति तावत्पर्यन्तं सौरमासः भवति। तदेव वयं मलयाळ वर्षेषु मेडमासम् इति वदति। मेषराशौ यदा सूर्यः प्रविशति, यदा गच्छति तावत्पर्यन्तं मेषमासः भवति। तदेव एकः सौरमासः। वृषभराशौ प्रविश्य वृषभराशात् यथा गमिष्यति तावत्पर्यन्तं वृषभमासः भवति। एवं गच्छति। एवं 12 मासाः मिलित्वा एकं सौरवर्षं भवति। तर्हि प्रत्येकं राशेः 30 अंशाः भवति। एकैकस्य अंशे प्रविश्य अग्रिम अंशे गच्छति तावत्पर्यन्तम् एकं सौरदिनं भवति। एवं 30 दिनानि मिलित्वा एकः सौरमासः भवति। तदेव अत्र उच्यते। तथा तस्य 30तमो भागः सौरं दिनं नाम रवेः एकांशभोगकालः। रविः तत्र राशेः एकांशे यावत् कालः भवति तावत्पर्यन्तम् एकं सौरदिनं। 30 सौरदिनानि एकः सौरमासः। 12 सौरमासाः एकं सौरवर्षं च भवति। मेषमासः, वृषभमासः, मिथुनमासः, कर्कमासः, सिंहमासः, कन्यामासः, तुलामासः, वृश्चिकमासः, धनुमासः, मकरमासः, कुम्भमासः, मीनमासः एकं सौरवर्षं। चान्द्रम् ऐन्दवः तिथिभिः तद्वत्
सूर्यचन्द्रयोगः अमावासी भवति। एवं चन्द्रः अपि गच्छति खलु। सूर्यः चन्द्रः च यदा एकस्मिन्नेव स्थाने भवति, एकस्मिन्नेव अंशे प्रविशति, तस्मिन् दिने अमावासी भवति। अमावास्यानन्तरं शुक्लपक्षप्रतिपदा भवति। पौर्णमीपर्यन्तं शुक्लपक्षः, ततः अमावास्यापर्यन्तं कृष्णपक्षश्च भवति। शुक्लपक्षप्रतिपदादारभ्य अमावास्यापर्यन्तं 30 तिथयः सन्ति। प्रत्येकं तिथिः चान्द्रदिनं भवति। 30 चान्द्रदिनम् एकः चान्द्रमासः। 12 चान्द्रमासाः एकं चान्द्रवर्षं च भवति। तत्र सूर्यसिद्धान्तस्य मानाध्याये 13 श्लोकः वर्तते। तिथिः करणमुद्वाह क्षौरं सर्वक्रियास्तथा व्रतोपवासयात्राणां क्रिया चान्द्रेण गृह्यते। तिथ्यर्थं करणं भवति। करणं पञ्चाङ्गेषु एकं भवति। तिथि, करण, विवाह, क्षौर, जातकर्म, व्रत, उपवास, यात्रादिक्रियासु चान्द्रमानं स्वीक्रियते। सावनम् एकस्य सूर्योदयात् अग्रिमसूर्योदयपर्यन्तं यः कालः सः सावनदिनमिति उच्यते। सूर्यस्य उदयद्वयान्तर्वर्ती कालः सावनं दिनं भवति इत्यर्थः। तत्रापि सूर्यसिद्धान्तस्य मानाध्याये 18-19 श्लोकौ वर्तेते। तदुदयं भानोः सावनं तत्प्रकीर्तितं सावनानि स्युरेतेन यज्ञकालविधिस्तुतैः सूतकादिपरिच्छेदो दिनमासाब्धपास्तथा मध्यमाग्रहभुक्तिस्तु सावनेनैव गृह्यते। यज्ञादिकालानां समयनिर्धारणाय जननमरणाद्यशौचानां निर्धारणाय दिनमासवर्षाधिपानां ज्ञानाय मध्यमग्रहगतिनिर्धारणाय च सावनं दिनं स्वीक्रियते। 30 सावनदिनानि एकः सावनमासः। 12 सावनमासाः एकं सावनवर्षं च भवति। नाक्षत्रम् तत्र सूर्यसिद्धान्तस्य मानाध्याये 15 श्लोकः भवति। भचक्रभ्रमणं नित्यं नाक्षत्रं दिनमुच्यते। नक्षत्रनाम्नामासास्तु ज्ञेयाः पर्वान्तयोगतः। अत्र नक्षत्रमण्डलस्य एकं भ्रमणम् एकं नाक्षत्रदिनं भवति। पौर्णमी यस्य नक्षत्रेण सह भवति तस्य नक्षत्रस्य नाम्ना सः मासः व्यवह्रियते। 30 नाक्षत्रदिनम् एकः नाक्षत्रमासः। 12 नाक्षत्रमासः एकं नाक्षत्रवर्षं च भवति। कृत्तिका नक्षत्रस्य देवः अग्निः भवति। अग्नेः प्रामुख्यात् वैदिककालादारभ्य कृत्तिका नक्षत्रस्य आद्यता प्रदत्ता आसीत्। अत्र सूर्यसिद्धान्तस्य मानाध्याये 16 श्लोकः भवति। कार्तिक्यादिषु संयोगे कृत्तिकादिद्वयं अन्त्योपान्त्यौ पञ्चमश्च त्रिधा मासत्रयं स्मृतम्। अत्र कृत्तिका नक्षत्रादारभ्य
नक्षत्रद्वयस्य योगः पूर्णिमया भवति। एवं क्रमशः मासानां नामानि भवन्ति। अन्त्योपान्त्यपञ्चममासेषु नक्षत्रत्रयस्य योगः भवति। मासस्य क्रमः एवं भवति। एतत् किमर्थम् इत्युक्ते नक्षत्राणि 27 सन्ति, मासाः तु 12 एव भवन्ति। तर्हि द्वयोः नक्षत्रयोः एकमासः चेत् तत्र 24 मासाः भवन्ति। पुनः 3 एव अवशिष्यते। तद् अन्तिमत्रयं नक्षत्रत्रयाणां योजनं करोति चेत् नक्षत्रद्वयस्य स्थाने नक्षत्रत्रयः चेत् तत्र 27 नक्षत्राणि अपि अन्तर्भवन्ति। तदेव अत्र उच्यते। तद् एकैकशः वक्ष्यामि। कृत्तिका-रोहिणी नक्षत्रसंयुक्ता पूर्णिमा कार्तिकमासः। मृगशिरः आर्द्रा नक्षत्रसंयुक्ता पूर्णिमा मार्गशीर्षमासः। पुनर्वसु पुष्य नक्षत्रसंयुक्ता पूर्णिमा पौषमासः। आश्लेषा मखा नक्षत्रसंयुक्ता पूर्णिमा माघमासः। पूर्वफाल्गुनी उत्तरफाल्गुनी नक्षत्रसंयुक्ता पूर्णिमा फाल्गुनमासः। चित्रास्वादि नक्षत्रसंयुक्ता पूर्णिमा चैत्रमासः। विशाखा अनुराधा नक्षत्रसंयुक्ता पूर्णिमा वैशाखमासः। ज्येष्ठा मूला नक्षत्रसंयुक्ता पूर्णिमा ज्येष्ठमासः। पूर्वाषाढा उत्तराषाढा नक्षत्रसंयुक्ता पूर्णिमा आषाढमासः। श्रवण धनिष्ठ नक्षत्रसंयुक्ता पूर्णिमा श्रावणमासः। शतभिषक् पूर्वभाद्रपद उत्तरभाद्रपद नक्षत्रसंयुक्ता पूर्णिमा भाद्रपदमासः। रेवती अश्वती भरणी नक्षत्रसंयुक्ता पूर्णिमा आश्विनमासः च भवति। एवं 12 मासाः, 12 नक्षत्रमासाः। पित्र्यं 30 तिथिभिः मासः चान्द्रः पित्र्यम् अहः स्मृतम्। अर्थात् 30 तिथिभिः एकः चान्द्रमासः भवति इति पूर्वोक्तम्। एकः चान्द्रमासः एकं पितृदिनं भवति। कृष्णपक्षसार्धसप्तम्यां पितृदिनारम्भः। एवं शुक्लपक्षसार्धसप्तम्यां रात्रेरारम्भः च भवति। वर्षमासादयः पूर्वोक्तरीत्या एव भवति। एवं युक्त्या चिन्त्यते चेत् पूर्णिमा पितृदिनस्य अर्धरात्रिः तथा अमावासी मध्याह्नमिति च भवति। अत एव श्राद्धकर्मसु पितृभोजनादिकम् अमावास्यां क्रियते। पितॄणां निवासः चन्द्रस्य ऊर्ध्वभागे इति विश्वासः। अत्र एकः चान्द्रमासः एकं पितृदिनं भवति। पुनः तर्हि 30 चान्द्रमासाः एकः पितृमासः भवति। एवं गच्छति। तर्हि एकस्य पितृदिनस्य आरम्भः कृष्णपक्षस्य सार्धसप्तम्यां, तर्हि कृष्णपक्षस्य सप्तमी तिथिः भवति खलु, तस्य अर्धभागादारभ्य, तस्य उत्तरार्धभागादारभ्य एव पितृदिनस्य आरम्भः भवति। एवं पितृदिनस्य आरम्भः कृष्णपक्षस्य सप्तमी तिथ्याः द्वितीयार्धे उत्तरार्धे आरभ्यते। एवं गत्वा यदा अमावासी भवति तदानीं पितृदिनस्य मध्याह्नं भवति। एवं यदा शुक्लपक्षस्य सप्तमी
दिनाङ्कस्य द्वितीयार्थं भवति तदानीं तत्र पितृदिनस्य रात्रौ आरभ्यते। एवं शुक्लपक्षस्य अर्थात् पूर्णिमा अत्र यदा पूर्णिमा भवति तदानीं पितृदिनस्य अर्धरात्रिः भवति इत्यर्थः। इतोपि 4 कालमानानि सन्ति, तद् श्वः पश्यामः। धन्यवादः।